परमात्मने नमः श्री नाम अष्टिनामस्त्र अर्जुन उवाच नाम सहस्रा जपते च पुनःपुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवा श्रीभगवान् उवाच मत्स्यं कूर्णं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूधनम् पद्मनाभं सहस्राक्षम् नवमालिं हलायुधं गोवर्धनम् हृषि वैकुण्ठं पुरुषोत्तमम् विश्वरूपं वासुदेवम् रामं नारायणं हरिं दामोदरं श्रीधरञ्च वेदाङ्गं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पाटकम् गवम कोटि प्रधानस्य अश्वने धर्षतस्य कन्यादान सखस्राणः फलं प्राप्नोति मानवः अमायां वा सौर्णमस्यां देकादस्यां तथैव च तथैव च सन्ध्याकाले स्मरे नित्यं प्रातःकाले तथैव च जपे मध्याजपेपाप प्रमुच्यपाप्यते श्रीकृष्णर्जुन संवाद विष्णु अष्टाविसन्तीनामस्तोत्रं संपूर्णम् वसुदे वसुतं देवं कं देवकी परमानन्दं कृष्णं वन्दे जगद् गुरुं कृष्णं वंदे जगद्गुरुं